श्रीगुरुवैरपाशरणं दशकम् ए ब्रह्माविन्दतपसु वैकुण्ठदर्शनौ एवं देवं चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योध्वं खलु सत्यलोकनिलये जातोसि धादा स्वयं यं शंसन्धि किरण्यगर्भमखिलत्रैलोक्यजीवात्मकं यो भोस्फीधरजोविकार तिघसन्नानासि सृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानस्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत् जगदांपते जगदां पते तपतपेत्येवं जिवैकायसीं वाणीं येन मसि श्रवश्रुतिसुखां कुर्वं स्तपप्रेरणां कोऽसौ मामवदत् दि जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनिश्चितवदा वाक्यार्थमुत्पश्यदा दिव्यं तपसा। तेन त्वमाराधितः तस्मै कश्चिदवानसि स्वनिलयं वैकुण्ठमेवाद्भुतं माया यत्र कदापि नो भादे जगद्भ्यो बहिः शोगप्रोथविमोहसात्वसमूहाः हावास्तु दूरं गदाका सान्द्रानन्दझरीजयत्र परमज्योतिप्रकाशात्मगे तत्ते विभाविदं विजयदे वैकुण्ठरूपं विभो यस्मिन्नाम च हरिमणिश्यामा ददा तत्पिशो नानाभूषणरत्नदीपि राजद्विमानालयाः भक्तिप्राप्त नदपदाः दिव्यन्दिव्या जनाः तत्ते थामनिरस्तसर्वशमलं वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृदा विद्युल्यतातुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योदिताशान्दरा त्वत्पादाम्बुजसौरभैगपुदुकात् लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिदे निजपदे रत्नासनाध्यासिदं भास्वत्कोडिलसत्किरीडकडगाध्याकल्पदि प्रागदि श्रीवल्साङ्गिदमातकौस्तुभमणिच्छायारुणं कारणं विश्वेषां तव रूपमैषदविधिः तत्ते विभो कालाम्भोदकलाय कोमलरुचीचक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसिदस्यन्दप्रसन्नानम् राजकम्बुगदारिपङ्गजधर श्रीमद्भुजामण्डलं स्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृदसम्भ्रमः कमलभूः त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृदार्थीभवन् जानास्येव मनीषिदं मम विभो ज्ञानं तदा पादय इत्याचष्ट तं त्वां भजे आताम्रे चरणे विनम्रमधदं हस्तेन हस्ते स्पृशन् बोधस्ते भविदानसर्गविधिभिः बन्धोऽभिसंजायते इत्याभाष्यगिरं प्रदोष्य नितराम् तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन् उल्लासयोल्लाकथां श्रीगुरुवायुरपाशरणम्